अजोनां रूपमन्नस्य मयुश्रेष्ठयतां जगः कर्तव्येन प्रजाभूतामधिकं भवगर्धमा श्रियं वासय मे कुले मातरं वन्दे मातरं श्रियं वासय मे कुले आर्द्रां देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे वेदवत्यै च धीमहि तन्नो सीता प्रचोदयात् ॐ महादेव्यै च विद्महे श्रीभोदक्यै च धीमहि तन्नो नीला प्रचोदयात् ॐ धनुर्धराय विद्महे सर्वदत्यै च धीमहि तन्नो दरा प्रचोदयात् धूपमाग्रापयामि मूर्धानं दिवोरगं पृथिव्या वैश्वानरं राजजातमग्निं दविरं सम्राजमतिञ्जनानाम्